श्री हनुमते नमः। अथ श्री हनुमत् स्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निरयं ध्रुवम्। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौर्यैर्नाम बलैर्युतं। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवते कदाचन।
क्रोडस्तु पिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवते कदाचन ध्वजनी धामनी चैव कंकाले कलह प्रिया कलही कंटके चापि अजामहिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निरयं ध्रुवम् ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातो भालं छायासुतोऽवतु कोटराक्षो दृशो पातो शिखी कण्ठनिभः श्रुति घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदाय
वरप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौते तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः। शनैश्चरकृता पीडा न भवते कदाचन। क्रोडस्तु पिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवते कदाचन। ध्वजनी धामनी चैव कंकाले कलह प्रिया। कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं। पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा। तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः। धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं। व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः। वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोति यत्र सन्देहं स याति निरयं ध्रुवम्। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः। धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशो पातु शिखी कण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्ष्यामेतां पठे नित्यं शौरेर्नाम बलैर्युतं।
सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभम् छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौते तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवते कदाचन। क्रोडस्तु पिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः। सौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य सौरिः कृता पीडा न भवते कदाचन। ध्वजनी धामनी चैव कंकाले कलह प्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यश्च शक्तितः। भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः। त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु। पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निरयं ध्रुवम्। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातो भालं छायासुतोऽवतु
कोटराक्षो दृशोपातो शिखीकण्ठनिभः श्रुते घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरेर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने सौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौते तस्य तुष्टो भवाम्यहं मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवते कदाचन क्रोडस्तु पिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवते कदाचन ध्वजनी धामनी चैव कंकाले कलह प्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामानि शनि भार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः
यः करोति यत्र सन्देहं स याति निरयं ध्रुवम्। ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम्। शिरो मे भास्करिः पातो भालं छायासुतोऽवतु कोटराक्षो दृशो पातो शिखी कण्ठनिभः श्रुति। घ्राणं मे विभीषणः पातु मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातु भुजो मे भयदोऽवतु। शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतोरभिनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौर्यैर्नाम बलैर्युतम्। सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदम्। क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवते कदाचन। क्रोडस्तु पिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवते कदाचन। ध्वजनी धामनी चैव कंकाले कलह प्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनि भार्याय नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिबर्हणम्। नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरो सदा तुङ्गाम्भोदितरङ्गस्य वातेन परिशोभिते। नानादेशागतः सद्भिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्य पञ्चखाद्यैश्च शक्तितः।
भजामि श्रीहनुमन्तं हेमकान्ते समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षड्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोऽर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोति यत्र सन्देहं स याति निरयं ध्रुवम् ॐ अस्य श्री शनिस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। श्रीनारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमम् शिरो मे भास्करिः पातो भालं छायासुतोऽवतु कोटराक्षो दृशो पातो शिखी कण्ठनिभः श्रुति घ्राणं मे विभीषणः पातो मुखं बलिमुखोऽवतु स्कन्धो संवर्तकः पातो भुजो मे भयदोऽवतु शौरिर्मे हृदयं पातो नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातो सर्वतोरभिनन्दनः पादौ मन्दगतिः पातो कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौर्यैर्नाम बलैर्युतं सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमुतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौते तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवते कदाचन क्रोडस्तु पिङ्गलो बभ्रो कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरिः कृता पीडा न भवते कदाचन ध्वजनी धामनी चैव कंकाले कलह प्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनि भार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ते सुख सौभाग्यं वर्धते।